श्रीमद्वाल्मीकि रामायणं युद्धकाण्डम् एकसप्ततितमः सर्गः। स्वबलं व्यतीतं दृष्ट्वा तुमुलं लोमहर्षणं भ्रातॄंश्च निहतान् दृष्ट्वा शक्रत् तुल्यपराक्रमान् पितृव्यौ चापि सन्दृश्य समरे सन्निपातितौ युद्धोन्मत्तं च मत्तं च भ्रातरौ राक्षस उत्तमौ चुकोप स महातेजाः ब्रह्मदत्तवरो युधि अधिकायः अद्रिसङ्काशः देवदानवदर्पः स भास्करसहस्रस्य सङ्गातम् इव भास्वरं रथमारुह्य शक्रारिः अभिदुद्राभवानरान् स विस्वार्य तदाचापं किरीटी मृष्टकुण्डलः नाम संश्रावयामास ननाद च महास्वनं तेन सिंहप्रणादेन नाम विश्रावणेन च जाशब्देन च भीमेन त्रासयामास वानरान् ते दृष्ट्वा देहमाहात्म्यं कुम्भकर्णः अयम् उत्थितः भयार्ताः वानराः सर्वे संश्रयन्ते परस्परं ते तस्य रूपमालोक्य यथा विष्णोः त्रिविक्रमे भयात् वानरयोधाः ते विद्रवन्ति ततस्ततः ते अतिकायं समासाद्य वानराः मूढचेतसः शरण्यं शरणं जग्मुः लक्ष्मण अग्रजम् आहवे ततो अतिकायं काकुत्स्थः रथस्थं पर्वतोपमं ददर्श धन्विनं दूरात् गर्जन्तं कालमेघवत् स तं दृष्ट्वा महाकायं राघवस्तु सुविस्मितः वानरान् सान्त्वयित्वा च विभीषणमुवाचः को असौ पर्वतसङ्काशः धनुष्मान् हरिलोचनः युक्ते हयमसहस्रेण विशाले स्यन्दने स्थितः स य एष निशितैः शूलैः सुतीक्ष्णैः प्रासतोमरैः अर्चिष्मद्भिः वृतः भाति भूतैरिव महेश्वरः कालजिह्वा प्रकाशाभिः एषः अभिविराजते आवृतः रथशक्तिभिः विद्युद्भिरिव तोयदः धनुंषि च अस्य सज्जानि हेमपृष्ठानि सर्वशः शोभयन्ति रथश्रेष्ठं चक्रचापम् इव अम्बरं य एष रक्षशार्दूलः रणभूमिं विराजयन् अभ्येतिरथिनां श्रेष्ठः रथेन आदित्यवर्चसा ध्वजशृङ्गप्रतिष्ठेन राहुणा अभिविराजते सूर्यरश्मिप्रभैः बाणैः दिशो दश विराजयन् त्रिनतं मेघनिर्ह्लादं हेमपृष्ठम् अलङ्कृतं शतक्रतुर्धनुप्रख्यं धनुश्च अस्य विराजते सध्वजः स पताकश्च सानुकर्षः महारथः चतुस्सादिसमायुक्तः मेघस्तनितन्निस्वनः विंशतिः दश च अष्टौ च तूण अस्य रथमास्थिताः कार्मुकाणि च भीमानि ज्याश्च काञ्चन पिङ्गलाः दौ च खड्गौ च पार्श्वस्थौ प्रदीप्तौ पार्श्वशोभितौ चतुर्हस्तत्सरुचितौ व्यक्तहस्तदश आयतौ रक्तकण्ठगुणैः धीरः महापर्वतसन्निभः कालः कालमहावक्त्रः मेघस्त इव भास्करः काञ्चन अङ्गदनद्दाभ्यां भुजाभ्याम् एष शोभते शृङ्गाभ्यामिव तुङ्गाभ्यां हिमवान् पर्वतोत्तमः कुण्डलाभ्याम् उभाभ्यां च भाति वक्त्रं सुभीषणं पुनर्वसु अन्तर्गतं परिपूर्णः निशाकरः आचक्ष्व मे महाबाहो त्वं येनं राक्षस उत्तमं यं दृष्ट्वा वानराः सर्वे भयार्ताः विद्रुता दिशः स पृष्ठः राजपुत्रेण रामेण अमिततेजसा आचचक्षे महातेजा राघवाय विभीषणः दशग्रीवः महातेजा राजा वैश्रवण अनुजः भीमकर्मा महात्मा हि रावणः राक्षसेश्वरः तस्य आसीद् वीर्यवान् पुत्रः रावणप्रतिमो बले वृद्धसेवी श्रुतिधरः सर्व अस्त्रविदुषाम्बरः अश्वपृष्ठे नागपृष्ठे खड्गे धनुषि कर्षणे भेदे सान्त्वे च दाने च नये मन्त्रे च सम्मतः यस्य बाहुं समाश्रित्य लङ्का भवति निर्भया तनयं धान्यमालिन्या अतिकायम् इमं विदुः एतेन आराधितः ब्रह्मा तपसा भावितात्मना अस्त्राणि च अपि अवाप्तानि रिपवश्च पराजिताः सुरासुरैः अवध्यत्वं दत्तम् अस्मै स्वयंभुवा एतच्च कवचं दिव्यं रथः च रविभास्करः एतेन शतशः देवाः दानवाश्च पराजिताः रक्षितानि च रक्षांसि यक्षाश्चापि निषूदिताः
वज्रं विष्ठम्बितं येन बाणैः इन्द्रस्य धीमता पाशः सलिलराजस्य युद्धे प्रतिहतः तथा एषः अतिकायः बलवान् राक्षसानाम् अथ ऋषभः स रावणसुतः धीमान् देवदानवदर्पः तद् अस्मिन् क्रियतां यत्नः क्षिप्रं पुरुषपुङ्गव पुरा वानरसैन्यानि क्षयं नयति सायकैः ततो अतिकायः बलवान् प्रविश्य हरिवाहिनी विस्फारयामास धनुर्ननाद च पुनः पुनः तं भीमवपुषं दृष्ट्वा रतस्थं रथिनां वरम् अभिपेतुः महात्मानः प्रधानाः ये वनौकसः कुमुदः द्विविधः मैन्दः नीलः शरभ एव च पादपैः गिरिशृङ्गैश्च युगपत्सम् अभिद्रवन् तेषां वृक्षांश्च शैलांश्च शरैः कनकभूषणैः अतिकायः महातेजाः चिच्चेद अस्त्रविदाम्बरः तांश्चैव सर्वान् स हरीन् शरैः सर्व आयसैः बली विव्याध अभिमुखान् संख्ये भीमकायः निशाचरः ते अर्दिता बाणवर्षेण भिन्नगात्राः पराजिताः न शेकुः अधिकायस्य प्रतिकर्तुं महाहवे तत्सैन्यं हरिवीराणां त्रासयामास राक्षसः मृगयूतम् इव क्रुद्धः हरियौवनदर्पितः स राक्षसेन्द्रः हरियूतपमध्ये न अयुध्यमानां निजगानकाञ्चेत् उत्पत्य रामं सदनुकलापि स गर्वितं वाक्यं इदं बभाषे रते स्थितो अहं शरचापपाणिः न प्राकृतं कञ्चन योधयामि यस्य अस्ति शक्तिः व्यवसाययुक्तः ददातु मे शीघ्रमिह अद्य युद्धं तत्तस्य वाक्यं ब्रुवतो निशम्य चुकोपसौमित्रिः अमित्रहन्ता अमृष्यमाणश्च समुत्पपात जग्राह चापं च ततः स्मयित्वा क्रुद्धः सौमित्रिः उत्पत्य तूणात् आक्षिप्य सायकं पुरस्तादधिकायस्य विचकर्ष महद्धनुः पूरयन् स महीं सर्वाम् आकाशं सागरं दिशः जाशब्दः लक्ष्मणस्य उग्रः त्रासयन् रजनीचरान् सौमित्रेः चापनिर्घोषं श्रुत्वा प्रतिभयं तथा विसिस्मये महातेजाः राक्षसेन्द्र आत्मजः बली तदा अधिकायः कुपितः दृष्ट्वा लक्ष्मणम् उत्थितम् आदाय निशितं बाणम् इदं वचनमब्रवीत् बालः त्वमसि सौमित्रे विक्रमेषु अविचक्षणः गच्छ किं कालसङ्काशं मां योजयितुम् इच्छसि न हि मद्बाहुसृष्टानां बाणानां हिमवानपि सोढुम् उत्सहते वेगम् अन्तरिक्षम् अतो मही सुखप्रसुप्तं कालाग्निं विबोधयितुम् इच्छसि न्यस्य चापं निवर्तस्व प्राणान् न जहि मद्गतः अथवा त्वं प्रतिस्तब्धः न निवर्तितुम् इच्छसि तिष्ठ प्राणान् परित्यज्य गमिष्यसि यमक्षयं पश्य मे निशितान् बाणान् रिपुदर्प निषूदनान् ईश्वर आयुधसङ्काशान् तप्तकाञ्चनभूषणान् एष ते सर्पसङ्काशः बाणः पास्यति शोणितं मृगराज इव क्रुद्धः नागराजस्य शोणितम् इत्येव मुक्त्वा संकृतः शरं धनुषि सन्ददे श्रुत्वा अधिकायस्य वचः सरोषं सगर्वितं संयति राजपुत्रः स चञ्चुकोप अतिबलः मनस्वी उवाच वाक्यं च ततो महार्तं न वाक्यमात्रेण भवान् प्रधानः न कत्तनात् सत्पुरुषा भवन्ति मयि स्थिते धन्वनि बाणपाणौ निदर्शयस्व आत्मबलं दुरात्मन् कर्मणा सूचय आत्मानं न विकर्तितुम् अर्हसि पौरुषेण तु यो युक्तः स तु शूरः इति स्मृतः सर्व आयुधसमायुक्तः धन्वी त्वं रथमास्थितः शरैः वा यदि वापि अस्त्रैः दर्शयस्व पराक्रमं ततः शिरस्ते निशितैः पातयिष्यामि अहं शरैः मारुतः कालसम्पक्वं वृन्तात् ताळफलं यथा अद्यते मामका बाणाः तप्तकाञ्चनभूषणाः पश्यन्ति रुधिरं गात्रात् बाणशल्य अन्तर उत्थितं बालः अयमिति विज्ञाय न च अवज्ञातुम् अर्हसि बालः वा यदि वा वृद्धः मृत्युं जानीहि संयुगे बालेन विष्णुना लोकाः त्रयः क्रान्ताः त्रिविक्रमैः लक्ष्मणस्य वच श्रुत्वा हेतुमत् परम अर्थवत् अधिकायः प्रचुक्रोध बाणं च उत्तममाददे ततो विद्याधरा भूताः देवा दैन्या महर्षयः गुह्यकाश्च महात्मानः तद् युद्धं द्रष्टुमागमन् ततो अधिकायः कुपितः चापमारोप्य सायकं लक्ष्मणाय प्रचिक्षेप सञ्चिपन् इव च अम्बरं
तम् आपतन्तं निशितं शरम् आशीविशोपमम् अर्धचन्द्रेण चिच्छेद लक्ष्मणः परवीरः तं निकृत्तं शरं दृष्ट्वा कृत्तभोगम् इव उरगम् अतिकायः भृशं क्रुद्धः पञ्चबाणान् समाददे तान् शरान् सम्प्रचिक्षेप लक्ष्मणाय निशाचरः तान् अप्राप्तान् शितैः बाणैः चिच्छेद भरत अनुजः स तान् चित्वा शितैः बाणैः लक्ष्मणः परवीरः आददे निशितं बाणं ज्वलन्तम् इव तेजसा तम् आदाय धनुश्रेष्ठे योजयामास लक्ष्मणः विचकर्ष च वेगेन विससर्ज च सायकं पूर्ण आयत विशिष्टेन शरेण नतपर्वणा ललाटे राक्षसश्रेष्ठम् आजगान स वीर्यवान् स ललाटे शरः मृगस्त मग्नः तस्य भीमस्य रक्षसः तदृशे शोणितेन आक्तः पन्नगेन्द्र इव अचले राक्षसः चकम्पे अथ लक्ष्मणेषु प्रपीडितः रुद्रबाणः तं घोरं यथा त्रिपुरगोपुरं चिन्तयामास च आश्वास्य विमृश्य च महाबलः साधु बाणनिपातेन श्लाघनीयो असि मे रिपुः विदाय एवं विदार्य आस्यं नियम्य च महाभुजौ स रथोपस्थम् आस्ताय रथेन प्रचचारः एवं त्रीन् पञ्च सप्तेति सायकान् राक्षसर्षभः आददे सन्ददे चापि विचकर्ष उत्ससर्ज च ते बाणाः कालसङ्काशाः राक्षसेन्द्र धनुच्छुताः हेमपुङ्काः रविप्रख्याः चक्रुः दीप्तम् इव अम्बरम् ततस्तान् राक्षस उत्सृष्टान् शर ओगान् राघव अनुजः असम्भ्रान्तः प्रचिच्छेद निशितैः बहुभिः शरैः तान् शरान् युधि सम्प्रेक्ष्य निकृत्तान् रावण आत्मजः चुकोप त्रिदशेन्द्र हरिः जग्राह निशितं शरं ससन्धाय महातेजास्तं बाणं सहसा उत्सृजत् तेन सौमित्रीम् आयान्तम् आजगान स्तनान्तरे अतिकायेन सौमित्रिः ताडितः युधि वक्षसि शुश्रावरुधिरं तीव्रं मदं मत्त इव द्विपः स चकार तदा आत्मानं विशल्यं सहसा विभुः जग्राह च शरं तीक्ष्णम् अस्त्रेणापि समाददे आग्नेयेन तदा अस्त्रेण योजयामास सायकं स जज्वाल तथा बाणः धनुष्यस्य महात्मनः अतिकायः अतितेजस्वी रौद्रम् अस्त्रं समाददे तेन बाणं भुजङ्ग आभं हेमपुङ्कम् अयोजयत् तद अस्त्रं ज्वलितं घोरं लक्ष्मणः शरमाहितम् अतिकायाय विचिक्षेप कालदण्डमिव अन्तकः आग्नेयास्त्र अभिसंयुक्तं दृष्ट्वा बाणं निशाचरः उत्ससर्ज तथा बाणं रौद्रं सूर्यास्त्र योजितं तौ उभौ अम्बरे बाणौ अन्योन्यम् अभिजग्नतुः तेजसा सम्प्रदीप्त अग्रौ क्रुद्धौ इव भुजङ्गमौ तौ अन्योन्यं विनिर्दह्य पेततुः पृथिवीतले निरक्षिषौ भस्मकृतौ न भ्राजते शरोत्तमौ तौ उभौ दीप्यमानौ स्म न भ्राजते महीतले ततो अतिकायः संक्रुद्धः त्वष्ट्रम् ऐशिकम् उत्सृजत् ततश्चिच्छेद सौमित्रिः अस्त्रम् ऐन्द्रेण वीर्यवान् ऐशिकं निहतं दृष्ट्वा कुमारः रावणात्मजः यां येन अस्त्रेण संक्रुद्धः योजयामास सायकं ततः तद् अस्त्रं चिक्षेप लक्ष्मणाय निशाचरः वायव्येन तदस्त्रेण निजगान स लक्ष्मणः अथ एनं शरदाराभिः दाराभिरिव तोयदः अभ्यवर्तत संक्रुद्धः लक्ष्मणः रावणात्मजम् ते अतिकायं समासाद्य कवचे वज्रभूषिते भग्न अग्रशल्याः सहसा पेतुः बाणामहीतले तान् मोगान् अभिसम्प्रेक्ष्य लक्ष्मणः परवीरः अभ्यवर्षत बाणानां सहस्रेण महायशाः स वृष्यमाणः बाण ओगैः अतिकायः महाबलः अवद्य कवचः संख्ये राक्षसः नैव विव्यते शरं च आशीविष आकारं लक्ष्मणाय व्यपासृजत् स तेन विद्धः सौमित्रिः मर्मदेशे शरेणः मुहूर्तमात्रं निस्सज्ञः हि अभवत् शत्रुतापनः
ततः सज्ञाम् उपालभ्य चतुर्भिः सायकोत्तमैः निजगानहयान् सङ्ख्ये सारथिं च महाबलः ध्वजस्य उन्मथनं कृत्वा शरवर्षैः अरिन्दमः असम्भ्रान्तः स सौमित्रिः तान् शरान् अभिलक्षितान् मुमोच लक्ष्मणः बाणान् वदार्थं तस्य रक्षसः न शशाक रुजं कर्तुं द्युधि तस्य नरोत्तमः अथ एनम् अभ्युपागम्य वायुः वाक्यमुवाचः ब्रह्मदत्तवरः हि एष अवध्यकवच आवृतः ब्राह्मेण अस्त्रेण बिन्दी येनम् एष वद्यः हि न अन्यथा अवद्य एष हि अन्येषाम् अस्त्राणां कवची बली। ततस्तु वायोः वचनं निशम्य सौमित्रिः इन्द्रपतिः प्रतिमानवीर्यः समाददे बाणमत उग्रवेगं तद्ब्राह्ममस्त्रं सकसा नियुज्य तस्मिन् वर अस्त्रे तु नियुज्यमाने सौमित्रिणा बाणवरे शिताग्रे दिशश्च चन्द्रार्कमहाग्रहाश्च नभश्च तत्रास ररास च उर्वी तं ब्राह्मण अस्त्रेण नियुज्य चापे शरं सपुङ्कं यमदूतकल्पं सौमित्रिः इन्द्र अरिसुतस्य तस्य ससर्जबाणं युधिवज्रकल्पं तं लक्ष्मण उत्सृष्ट विवृद्धवेगं समापतन्तं श्वसन उग्रवेगं सुपर्ण वज्रोत्तमचित्रपुङ्खं तद् अतिकायः समरे ददर्श तं प्रेक्षमाणः सहसा अतिकायः जगानबाणैः निशितैरनेकैः ससायकः तस्य सुपर्णवेगः तथा अतिवेगेन जगामपार्श्वं तमागतं प्रेक्ष्य तदा अतिकायः बाणं प्रदीप्त अन्तककालकल्पं जगानशक्तिरुष्टिगदाकुटारैः शूलैः शरैश्चापि अविपन्नचेष्टः तानि आयुधानि अद्भुतविग्रहाणि मोघानि कृत्वा स शरः उग्र अग्निदीप्तः प्रगृह्य तस्य एव किरीटजुष्टं तदा अतिकायस्य शिरः जहार तच्चिरः स शिरस्त्राणं लक्ष्मणः इषुप्रमर्दितं पपात सहसा भूमौ शृङ्गं हिमवतो यथा तं भूमौ पतितं दृष्ट्वा विक्षिप्त अम्बरभूषणं बभूवुः व्यथिताः सर्वे हतशेषा निशाचराः ते विषण्णमुखाः दीनाः प्रहारजनितश्रमाः विनेदुः उच्चैः भगवः सहसा विस्वरैः स्वरैः ततस्तत्परितं याता निरपेक्षा निशाचराः पुरीम् अभिमुखा भीताः द्रवन्तः नायक के हते प्रकर्षयुक्ता बहवस्तु वानराः प्रतिम आननाः तदा अपूजयन् लक्ष्मणम् इष्टभागिनं हते रिपौ भीमबले दुरासदे अतिबलम् अतिकायम् अभ्रकल्पं युधि विनिपात्य स लक्ष्मणप्रकृष्टः त्वरितमथ तदा स रामपार्श्वं कपिनिवहैश्च सुपूजितः जगाम इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 170तमः सर्गः। सीतारामाभ्यां नमः। 270तमः सर्गः। अतिकायं हतं श्रुत्वा लक्ष्मणेन महात्मना उद्वेगम् अगमत् राजा वचनं च इदमब्रवीत् धूम्राक्षः परम अमर्षि सर्वशास्त्रभृताम्बरः अकम्पनः प्रहस्तश्च कुम्भकर्णः तथैव च एते महाबला वीराः राक्षसाः युद्धकाङ्क्षिणः जेतारः परसैन्यानां परैः नित्य अपराजिताः सैन्याः ते हता वीराः रामेण अक्लिष्टकर्मणा राक्षसाः सुमहाकायाः नानाशस्त्रविशारदाः अन्ये च बहवः शूराः महात्मानः निपातिताः प्रख्यातबलवीर्येण पुत्रेण इन्द्रजिता मम तौ भ्रातरौ तदा बद्धौ घोरैः दत्तवरैः शरैः यन्न शक्यं सुरैः सर्वैः असुरैः वा महाबलैः मोक्तुं तद् बन्धनं घोरं यक्षगन्धर्वपन्नगैः तन्न जाने प्रभावैः वा मायया मोहनेन वा शरबन्धात् विमुक्तौ तौ भ्रातरौ रामलक्ष्मणौ ये योधा निर्गताः शूराः राक्षसा मम शासनात् ते सर्वे निगताः युद्धे वानरैः सुमहाबलैः तं न पश्यामि अहं युद्धे यो अद्य रामं स लक्ष्मणं नाशयेत् स बलं वीरं स सुग्रीवं विभीषणम् अहोसु बलवान् रामः महद् अस्त्रबलं च वै यस्य विक्रमम् आसाद्य राक्षसाः निधनं गताः तं मन्ये राघवं वीरं नारायणम् अनामयं तद्भयात् हि पुरी लङ्का पिहितद्वारतोरणा अप्रमत्तैश्च सर्वत्र गुल्मे रक्ष्या पुरी तु इयम्
अशोकवनिका चैव यत्र सीता अभिरक्ष्यते निष्क्रमः वा प्रवेशः वा ज्ञातव्यः सर्वदा एव नः यत्र यत्र भवेद्गुल्मः तत्र तत्र पुनः पुनः सर्वतश्चापि तिष्ठध्वं स्वैः परिवृता बलैः द्रष्टव्यं च पदं तेषां वानराणां निशाचराः प्रदोषे वा अर्धरात्रे वा प्रत्यूषे वापि सर्वशः न अवज्ञा तत्र कर्तव्या वानरेषु कदाचन द्विषताम्बलमुद्यक्तम् आपतत्किं स्थितं यथा ततस्ते राक्षसाः सर्वे श्रुत्वा लङ्काधिपस्य तत् वचनं सर्वम् आतिष्ठन् यथावत्तो महाबलाः तान् सर्वान् हि समादिश्य रावणः राक्षसाधिपः मन्युशल्यं वहन्दीनः प्रविवेश स्वम् आलयं ततः सन्दीपितकोपवह्निः निशाचराणामधिपः महाबलः तदेव पुत्रव्यसनं विचिन्तयन् मुहुर्मुहुश्चैव तदा विनिश्वसन्। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये द्विसप्ततितमः सर्गः। सीतारामाभ्यां नमः। 3सप्ततितमः सर्गः। ततो हतान् राक्षसपुङ्गवान् तान् देवान्तकादि त्रिशिरः अधिकायान् रक्षोगणाः तत्र हत अवशिष्टाः ते रावणाय त्वरिताः शशंसुः। ततो हतान् तान् सकसा निशम्य राजा महाबाष्परिप्लुत अच्छः पुत्रक्षयं भ्रातृवधं च घोरं विचिन्त्य राजा विपुलं प्रदध्यौ। ततस्तु राजानमुदीच्य दीनं शोकार्णवे सम्परिप्लुत परिप्लवानं रतर्षभः राक्षसराजसूनुः तम् इन्द्रजित् वाक्यमिदं बभाषे न तातमोहं परिगन्तुमर्हसे यत्र इन्द्रजित् जीवति नैऋतेश न इन्द्रारी बाण अभिगतः हि कश्चित् प्राणान् समर्थः समरे अभिपातुं पश्य अद्य रामं सखलक्ष्मणेन मद्बाणनिर्भिन्न विकीर्णदेहं गतायुषं भूमितले शयानं शितैः शरैः आचित सर्वगात्रम् इमां प्रतिज्ञां शृणुर शक्रशत्रोः सुनिश्चितां पौरुषदैवयुक्ताम् अद्य एव रामं सखलक्ष्मणेन सन्तर्पयिष्यामि शरैरमोघैः अद्य इन्द्रवैवस्वत विष्णुरुद्र साध्याश्च वैश्वानर चन्द्रसूर्याः द्रक्ष्यन्ति मे विक्रमम् अप्रमेयं विष्णोः इव उग्रं बलियज्ञवाठे। स एवमुक्त्वा त्रिदशेन्द्रशत्रुः अपृच्छ्य राजानम् अधीनसत्त्वः समारुरोह अनिलतुल्यवेगं रथं करश्रेष्ठ समाधियुक्तं सम् आस्थाय महातेजा रथं हरिरथोपमं जगाम सहसा तत्र यत्र युद्धम् अरिन्दमः तं प्रस्थितं महात्मानं अनुजग्मुहो महाबलाः संहर्षमाणाः बहवः धनुप्रवरपाणयः गजस्कन्दगताः केचित् परमवाजिभिः व्याघ्रवृश्चिकमार्जार खर उष्ट्रैश्च भुजङ्गमैः वराहैः श्वापदैः सिंहैः जम्बुकैः पर्वतोपमैः काकहंसमयूरैश्च राक्षसा भीमविक्रमाः प्रासपट्टिशनिस्त्रिंश परश्वद गदाधराः भूषुण्डे मुद्गर आयष्टि शदग्नि परिगायुधाः स शङ्खनिनदैः पूर्णैः भैरीणां चापि निस्वनैः जगाम त्रिदशेन्द्र अरिराजिं वेगेन वीर्यवान् स शङ्खशशिवर्णेन छत्रेण रिपुसूदनः रराजप्रतिपूर्णेन नभश्चन्द्रमसा यथा बीजमानः ततो वीरः हैमैः हेमविभूषणः चारुचामरमुख्यैश्च मुख्यः सर्वधनुष्मतां स तु दृष्ट्वा विनिर्यान्तं बलेन मकतावृतं राक्षस अधिपतिः श्रीमान् रावणः पुत्रमब्रवीत् त्वम् अप्रतिरथः पुत्र त्वया वै वासवः जितः किं पुनः मानुषं दृश्यं निगनिष्यसि राघवं तथा उक्तः राक्षसेन्द्रेण प्रत्यगृह्णात् महाशिषः ततस्तु इन्द्रजितात् लङ्का सूर्यप्रतिमतेजसा रराज अप्रतिवीर्येण द्यौः इव अर्केण भास्वता स सम्प्राप्य महातेजा युद्धभूमिम् अरिन्दमः स्थापयामास रक्षांसि रथं प्रति समन्ततः ततस्तु हुतभोक्तारं हुतबुक् सदृशप्रभः जुहुवे राक्षसश्रेष्ठः विधिवत् मन्त्रसत्तमैः स हविहीलाजसत्कारैः माल्यगन्धपुरस्कृतैः जुहुवे पावकं तत्र राक्षसेन्द्रः प्रतापवान् शस्त्राणि शरपत्राणि समिदः अथ विभीतिकाः लोहितानि च वासांसि स्रुवं काष्णायसं तथा स तत्र अग्निं समास्तीर्य शरपत्रैः स्तोमरैः छागस्य कृष्णवर्णस्य गलं जग्राह जीवत
जीवतः सकृदेव समिद्धस्य विधूमस्य महा अर्चिषः बभूवुः तानि लिङ्गानि विजयं यानि अदर्शयन् प्रदक्षिण आवर्तशिखः तप्तकाञ्चन सन्निभः हविः तत्प्रतिजग्राह पावकः स्वयं मुदितः सः अस्त्रम् आहारयामास ब्राह्मम् अस्त्रविशारदः धनुश्च आत्मरथं चैव सर्वं तत्र अभ्यमन्त्रयत् तस्मिन् आहूयमाने अस्त्रे हूयमाने च पावके स अर्कग्रह इन्दुनक्षत्रं वित्तत्रास नभस्थलं स पावकं पावकदीप्ततेजा हुत्वा महेन्द्रप्रतिमप्रभावः स चापबाण असि रथ अश्वसूतः खे अन्तर्ददे आत्मानम् अचिन्त्यवीर्यः ततो हयरथाकीर्णं पताकाध्वज शोभितं निर्ययौ राक्षसबलं नर्दमानं युयुत्सया ते शरैः बहुभिः चित्रैः तीक्ष्णवेगैः अलङ्कृतैः तोमरैः अङ्कुशैश्चापि वानरान् जग्नुः आहवे रावणिः तु संक्रुद्धः तान् निरीक्ष्य निशाचरान् हृष्टा भवन्तः युध्यन्तु वानराणां जिगांसया ततस्ते राक्षसाः सर्वे गर्जन्तः जयकाङ्क्षिणः अभ्यवर्षन् ततो घोरं वानरान् शरवृष्टिभिः सा तु नालीकनाराचैः गदाभिः मुसलैरपि रक्षोभिः संवृतः सङ्के वानरान् विचकर्षः ते वद्यमानाः समरे वानराः पादप आयुधाः अभ्यवर्षन्त सहसा रावणीं शैलपादपैः इन्द्रजित्तो तदा क्रुद्धः महातेजा महाबलः वानराणां शरीराणि व्यदमत् रावण आत्मजः शरेण एकेन च हरीर्नव पञ्च च सप्त च विभेद समरे क्रुद्धः राक्षसान् सम्प्रकर्षयन् स शरैः सूर्यसङ्काशैः शातकुम्भविभूषणैः वानर समरे वीरः प्रममाथ सुदुर्जयः ते भिन्नगात्राः समरे वानराः शरपीडिताः पेतुर्मथितसङ्कल्पाः सुरैरिव महा असुराः ते तपन्तम् इव आदित्यं घोरैः बाणगभस्तिभिः अभ्यधावन्त संक्रुद्धाः संयुगे वानरर्षभाः ततस्तु वानराः सर्वे भिन्नदेहाः विचेतसः व्यथिताः विद्रवन्ति स्म रुधिरेण समुच्चिताः रामस्य अर्थे पराक्रम्य वानराः त्यक्तजीविताः नर्दन्तः ते अनिवृत्ताः तु समरे स शिलायुधाः ते द्रुमैः पर्वताग्रैस्तु समरे स शिलायुधाः ते द्रुमैः पर्वताग्रैश्च शिलाभिश्च प्लवङ्गमाः अभ्यवर्षन्त समरे रावणीं समवस्थिताः तं द्रुमाणं शिलानां च वर्षं प्राणहरं महत् व्यपोहत महातेज रावणिः समितिञ्जयः ततः पावकसङ्काशैः शरैः आशीविशोपमैः वानराणामनेकानि बिभेद समरे प्रभुः अष्टादश शरैस्तीक्ष्णैः स विद्वा गन्धमादनं विव्यादनभिश्चैव नलं दूरातवस्थितं सप्तभिस्तु महावीर्यः मैन्दं मर्मविदारणैः पञ्चभिः विशिकैश्चैव गजं विव्याधसंयुगे जाम्बवन्तं तु दशभिः नीलं त्रिंशद्भिः एव च सुग्रीवं वृषभं चैव सो अङ्गदं द्विविधं तदा घोरैः दत्तवरैः तीक्ष्णैः निष्प्राणान् अकरोत्तदा अन्यानपि तदा मुख्यान् वानरान् बहुभिः शरैः अर्धयामास संक्रुद्धः कालाग्निरिव मूर्छितः स शरैः सूर्यसङ्काशैः सुमुक्तैः शीघ्रगामिभिः वानराणामनेकानि निर्ममन्तमहारणे आकुलां वानरीं सेनां शरजालेन पीडितां हृष्टः स परया प्रीत्या ददर्श शतजोच्छिताम् पुनरेव महातेजा राक्षसेन्द्र आत्मजः बलि संसृज्य बाणवर्षं च शस्त्रवर्षं च दारुणं ममर्दवानर अनेकं परितः इंद्रजित् बलि स्वसैन्यमुत्सृज्य समेत्य तूर्णं महा आहवे वानरवाहिनीषु अदृश्यमानः शरजालमुग्रं ववर्ष नीलाम्बुधरः यथा अम्बुः ते शक्रजित् बाणविशीर्णदेहाः मायाहताः विस्वरम् उन्नदन्तः रणे निपेतुः हरयः अद्रिकल्पाः यथा इन्द्रवज्र अभिहता नगेन्द्राः ते केवलं सन्ददृशुः शिताघ्रान् बाणान् रणे वानरवाहिनीषु मायाविगूढं च सुरेन्द्रशत्रुं न च अत्र तं राक्षसम् अपि अपश्यन् तत्सरक्षोऽधिपतिः महात्मा सर्वाः दिशो बाणगणैः शिताग्रैः प्रच्छादयामास रविप्रकाशैः विदारयामास च वानरेन्द्रान् सशूलनिस्त्रिंश
परश्वदानि व्याविद्धदीप्त अनल सप्रभाणि स विस्फुलिङ्गः उज्ज्वल पावकानि ववर्ष तीव्रं प्लवगेन्द्रसैन्ये ततो ज्वलन शङ्काशैः बाणैः वानरयूतपाः ताडिताः शक्रजित् बाणैः प्रफुल्ला इव किंशुकाः ते अन्योन्यमभिसर्पन्तः निनन्दश्च विस्वरं राक्षसेन्द्र अस्त्रनिर्भिन्नाः निपेतुः वानरषभाः उदीक्षमाणाः गगनं केचित् नेत्रेषु ताडिताः शरैः विविशुः अन्योन्यं पेतुश्च जगतीतले हनुमन्तं च सुग्रीवम् अङ्गदं गन्धमादनं जाम्बवन्तं सुषेणं च वेगदर्शिनम् एव च मैन्दं च द्विविधं नीलं गवाक्षं गवयं तथा केसरिं हरिलोमानं विद्युद्दंष्ट्रं च वानरं सूर्य आननं ज्योतिमुखं तथा दधिमुखं हरिं पावकाक्षः नलं चैव कुमुदं चैव वानरं प्रासैः शूलैः शितैर्बाणैः इन्द्रजित् मन्त्रसंहितैः विव्याधहरिशार्दूलान् सर्वान् तान् राक्षसोत्तमः स वै गदाभिः हरियूतमुख्यान् निर्भिद्य बाणैः तपनीयवर्णैः ववर्ष रामं शरवृष्टिजालैः सलक्ष्मणं भास्कररश्मिकल्पैः स बाणवर्षैः अभिवृश्यमाणः दाराणि पातानिव तान् अचिन्त्य समीक्षमाणः परम अद्भुत श्रीरामः तदा लक्ष्मणम् इति उवाच असौ पुनर्लक्ष्मणराक्षसेन्द्रः ब्रह्मास्त्रम् आश्रित्य सुरेन्द्रशत्रुः निपातयित्वा हरिसैन्यम् अस्मान् शितैः शरैः अर्दयति प्रसक्तं स्वयंभुवा दत्तवरः महात्मा समाहितः अन्तर्हित भीमकायः कथं नु शक्यः युधि नष्टदेहः निघन्तुम् अद्य इन्द्रजित् उद्यत अस्त्रः मन्ये स्वयंभो भगवान् अचिन्त्यः तस्य एतद् अस्त्रं प्रभवश्च यो अस्य बाण अवपातं त्वम् इह अद्य विद्धीमन् मया सह अव्यग्रमणाः सहस्व प्रच्चादयति एष हि राक्षसेन्द्रः सर्वादिशः सायकवृष्टिजालैः एतच्च सर्वं पतित अग्रयशूरं न भ्राजते वानरराजसैन्यम् आवां तु दृष्ट्वा पतितौ विसज्ञौ निवृत्तयुद्धौ हतहर्षरोषौ ध्रुवं प्रवेक्ष्यति अमर वासम् असौ समासाद्य रण अग्रयलक्ष्मी ततस्तुतौ इन्द्रजितः अस्त्रजालैः बभूवधुः तत्र तदा विशस्तौ स चापितौ तत्र विषादयित्वा ननादहर्षाद् युधिराक्षसेन्द्रः ततस्तदा वानरसैन्यमेवं रामं च सङ्ख्ये सखलक्ष्मणेन विषादयित्वा सहसा विवेश पुरीं दशग्रीवभुज अभिगुप्ता संस्तूयमानः स तु जातु दानैः पित्रे च सर्वं कृषितो अभ्युवाच इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 370तमः सर्गः सीतारामाभ्यां नमः। 70तमः सर्गः तयोः तदासादितयोः रणाग्रे मुमोहसैन्यं हरियूतपानां सुग्रीवनील अङ्गदजाम्बवन्तः न चापि किञ्चित् प्रतिपेदिरेते ततो विषण्णं समवेक्ष्य सर्वं विभीषणः बुद्धिमतां वरिष्ठः उवाच शाकामृगराजवीरान् आश्वासयन् अप्रतिमैः वचोभिः मा भैष्टनास्ति अत्र विषादकालः यदा आर्यपुत्रौ हि अवशौ विषण्णौ स्वयंभुवः वाक्यमतो उद्वहन्तौ यत्सादितौ इन्द्रजित अस्त्रजालैः तस्मै तु दत्तं परमास्त्रमेत स्वयंभुवा ब्राह्मम् अमोघवीर्यं तन्मानयन्तौ युधिराजपुत्रौ निपातितौ को अत्र विषादकालः ब्राह्ममस्त्रं ततो धीमान् मानयित्वा तु मारुतिः विभीषणवचः श्रुत्वा हनुमानिदमब्रवीत् अस्मिन् अस्त्रहते सैन्ये वानराणां तरस्विनां यो धारयते प्राणान् तं आश्वासयामहे तौ उभौ युगपद्वीरौ हनुमद् राक्षसोत्तमौ उल्काहस्तौ तदा रात्रौ रणशीर्षे विचेरतुः भिन्नलाङ्गूलहस्त ऊरुपाद अङ्गुली शिरोधरैः स्रवद्भिः शतजं गात्रैः प्रस्रवद्भिः समन्ततः पतितैः पर्वत आकारैः वानरैः अभिसंवृतां शस्त्रैः पतितैः दीप्तैः ददृशा ते वसुन्धरां सुग्रीवमङ्गदं नीलं शरभं गन्धमादनं जाम्बवन्तं सुषेणं च वेगदर्शिनमेव च मैन्दं नलं ज्योतिर्मुखं द्विविधं चापि वानरं विभीषणः हनुमान् च ददृशा ते हतान्रणे सप्तषष्टिः हताः कोट्यः वानराणां तरस्विनाम् अह्नः पञ्चमशेषेण
वल्लभेन स्वयंभुवः सागर ओगनिभं भीमं दृष्ट्वा बाणार्दितं बलं मार्गतेजाम्बवन्तं च हनुमान् स विभीषणः स्वभावजरया युक्तं वृद्धं शरशतैश्चितं प्रजापतिसुतं वीरं शाम्यन्तम् इव पावकं दृष्ट्वा सम् अभिसङ्क्रम्य पौलस्त्यः वाक्यमब्रवीत् कश्चित् आर्य शरैः तीक्ष्णैः न प्राणाः ध्वंसिताः तव विभीषणवचः श्रुत्वा जाम्बवान् ऋक्षपुङ्गवः कृष्णात् अभ्युद्गिरन् वाक्यम् इदं वचनमब्रवीत् नैऋतेन्द्र महावीर्य स्वरेण त्वाम् अभिलक्षये विद्धगात्रः शितैः बाणैः न त्वां पश्यामि चक्षुषा अञ्जनासु प्रजायेन मातरिश्वा च सुव्रत हनुमान् वानरश्रेष्ठः प्राणान् धारयते क्वचित् श्रुत्वा जाम्बवतः वाक्यम् उवाच इदं विभीषणः आर्यपुत्रो अधिक्रम्य कस्मात् पृच्छसि मारुतिं नैव राजनि सुग्रीवे न अङ्गदे नापि राघवे आर्यसन्दर्शितः स्नेहः यथा वायुसुते परः विभीषणवच श्रुत्वा जाम्बवान् वाक्यमब्रवीत् शृणु नैऋत शार्दूल यस्मात् पृच्छामि मारुतिम् अस्मिन् जीवति वीरे तु हतमपि अहतं बलं हनुमति उज्जितप्राणे जीवन्तः अपि मृता वयं धरते मारुतिः तात मारुतप्रतिमो यदि वैश्वानरसमः वीर्यः जीवित आशा ततो भवेत् ततो वृद्धम् उपागम्य विनयेन अभ्यवादयत् गृह्य जाम्बवतः पादौ हनुमान् मारुतात्मजः श्रुत्वा हनुमतः वाक्यं तदा विव्यथित इन्द्रियः पुनर्जातमिव आत्मानं मन्यते स्म ऋक्षपुङ्गवः ततो अब्रवीत् महातेजा हनुमन्तं स जाम्बवान् आगच्छ हरिशार्दूल वानरान् त्रातुमर्हसि न अन्यो विक्रमपर्याप्तः त्वं येषां परमस्सखा त्वत्पराक्रमकालो अयं न अन्यं पश्यामि कञ्चन ऋक्षवानरवीराणाम् अनीकानि प्रकर्षय विशल्यौ कुरु च आचापि एतौ साधितौ रामलक्ष्मणौ गत्वा परमम् अध्वानम् उपरि सागरं हिमवन्तं नगश्रेष्ठं हनुमन् गन्तुमर्हसि ततः काञ्चनम् अत्युच्छं ऋषभं पर्वतोत्तमं कैलासशिखरं च अत्र द्रक्ष्यसि अरिनिषूदन तयोः शिखरयोः मध्ये प्रदीप्तम् अतुलप्रभं सर्व औषधियुतं वीर द्रक्ष्यसि ओषधिपर्वतं तस्य वानरशार्दूल चतस्रः मूर्ध्नि सम्भवाः द्रक्ष्यसि ओषधयः दीपयन्तीः दिशो दश मृतसञ्जीविनीं चैव विशल्यकरणीमपि सुवर्णकरणीं चैव सन्धानीं च महौषधीं ताः सर्वाः हनुमन् गृह्य क्षिप्रमागन्तुमर्हसि आश्वासय हरीन् प्राणैः योज्य गन्धवहात्मजः श्रुत्वा जाम्बवतः वाक्यं हनुमान् मारुतात्मजः आपूर्यत बल उद्दर्शैः वायुवेगैः इव अर्णवः स पर्वत तटाग्रस्तः पीडयन् पर्वतोत्तमं हनुमान् दृश्यते वीरः द्वितीय इव पर्वतः हरिपादविनिर्भग्नः निशसादसपर्वतः न शशाक तदा आत्मानं वोढुं वृषनिपीडितः तस्य पेतुः नगाः भूमौ हरिवेगाच्च जज्ज्वलुः शृङ्गाणि च व्यकीर्यन्त पीडितस्य हनुमता तस्मिन् सम्पीड्यमाने तु भग्नद्रुमशिलातले न शेकुः वानराः स्थातुं गूर्णमानेन गौतमे सा गूर्णितमहाद्वारा प्रभग्न गृहगोपुराः लङ्का त्रासाकुला रात्रौ प्रनृत्येव अभवत्तदा पृथ्वीधर संकाशः निपीड्य पृथ्वीधरं पृथ्वीं क्षोभयामास स अर्णवा मारुतात्मजः आरुरोह तदा तस्मात् हरिः मलयपर्वतं मेरुमन्दरसङ्काशं नानाप्रस्रवणाकुलं नानाद्रुमलताकीर्णं विकासि कमलोत्फलं सेवितं देवगन्धर्वैः षष्टियोजनमुश्रितं विद्याधरैः मुनिगणैः अप्सरोभिः निषेवितं नानामृगगणाकीर्णं बहुकन्दरशोभितं सर्वान् आकुलयन्तस्त्र तत्र यक्षगन्धर्वकिन्नरान् हनुमान् मेघसङ्काशः बभृदे मारुतात्मजः पद्भ्यां तु शैलमापीड्य बडवा मुखं विवृत्त
विवृत्य उग्रं ननाद उच्चैः त्रासयन् रजनीचरान् तस्य नानद्यमानस्य श्रुत्वा निनदमुत्तमं लङ्कास्थाः राक्षसव्याघ्राः न शेकुः स्पन्दितुं क्वचित् नमस्कृत्वा समुद्राय मारुतिः भीमविक्रमः राघवार्ते परं कर्म समीहत परन्तपः स पुच्छमुद्यम्य भुजङ्गकल्पं विनम्य पृष्ठं श्रवणे निकुच्य विवृत्य वक्त्रं वडवामुकाभम् आपुप्लुवे व्योम्नि स चण्डवेगः स वृक्षखण्डान् तरसा जगार शैलान् शिलाः प्राकृतवानरांश बाहुरुवेग उद्गत सम्प्रणुन्नाः ते क्षीणवेगाः सलिले निपेतुः स तौ प्रसार्य उरगभोगकल्पौ भुजौ भुजङ्गारि निकाशवीर्यः जगामशैलं नगराजम् अग्रयं दिशप्रकर्षन्निव वायुसूनुः ससागरं घूर्णितवीचिमालं तद् अम्बसा भ्रामित सर्वसत्वं समीक्षमाणः सहसा जगाम चक्रं यथा विष्णुकराग्रमुक्तं स पर्वतान् पक्षिगणान् सरांसि नदीस्तटाकानि पुरोत्तमानि स्वीताञ्जनान् तानपि सम्प्रवीक्ष्य जगामवेगात् पितृतुल्यवेगः आदित्यप्रथमाश्रित्य जगाम स गतश्रमः हनुमान् त्वरितः वीरः पितृतुल्यपराक्रमः जवेन महता युक्तः मारुतिः वातरं हसा जगाम हर्षार्दोलः दिशशब्देन नादयन् स्मरन् जाम्बवतः वाक्यं मारुतिः भीमविक्रमः ददर्श सहसा चापि हिमवन्तं महाकपिः नानाप्रस्रवणोपेतं बहुकन्दरनिर्जरं श्वेत अभ्रचय सङ्काशैः शिखरैः चारुदर्शनैः शोभितं विविधैः वृक्षैः अगमत्पर्वतोत्तमं सतं समासाद्य महानगेन्द्रम् अतिप्रवृद्ध उत्तम हेमशृङ्गं ददर्श पुण्यानि महाश्रमाणि सुरश्रीसङ्ग उत्तमसेवितानि स ब्रह्मकोश रजत आलयं च शक्रालयं रुद्रशर प्रमोक्षं हयाननं ब्रह्मशिरश्च दीप्तं ददर्श वैवस्वत किङ्करांश वह्नि आलयं वैश्रवणालयं च सूर्यप्रभं सूर्यनिबन्धनं च ब्रह्मालयं शङ्करकार्मुकं च ददर्शता नाभिं च वसुन्धरायाः कैलासमग्र्यं हिमवत्शिलां च तं वै वृषं काञ्चनशैलमग्र्यं प्रदीप्त सर्व औषधि सम्प्रदीप्तं ददर्श सर्व औषधि पर्वतेन्द्रं सतं समीक्ष्य अनलराशिदीप्तं विसिस्मये वासव दूतसूनुः आप्लुत्य तं च औषधिपर्वतेन्द्रं तत्र औषधीनां विषयं चकार स योजनसहस्राणि समतीत्य महाकपिः दिव्य औषधिधरं शैलं व्यचरन् मारुतात्मजः महौषधयः ततः सर्वाः तस्मिन् पर्वतसत्तमे विज्ञाय अर्थिनम् आयान्तं ततो जग्मुः अदर्शनं सता महात्मा हनुमान् अपश्यन् चुकोपरोषाच्च भृशं ननाद अमृष्यमाणः अग्निसमानचक्षुः महीधरेन्द्रं तमुवाच वाक्यं किमेतदेवं सुविनिश्चितं ते यद्राघवेन असि कृत अनुकम्पः पश्य अद्य मद्बाहुबल अभिभूतः विकीर्णम् आत्मानमतो नगेन्द्र स तस्य शृङ्गं स नगं स नागं स काञ्चनं धातुसहस्रजुष्टं विकीर्णकूटं ज्वलित अग्रसानुं प्रगृह्य वेगात् सहसा उन्ममाथ सतं समुत्पाट्य कमुत्पपात वित्रास्य लोकान् स असुरेन्द्रान् संस्तूयमानः कचरैः अनेकैः जगाम वेगात् गरुड उग्रवेगः स भास्कर अध्वानम् अनुप्रपन्नः तं भास्कराभं शिखरं प्रगृह्य बभौ तदा भास्करसन्निकाशः रवेः समीपे प्रतिभास्कराभः सतेन शैलेन भृशम्रराज शैलोपमः गन्धवः आत्मजस्तु सहस्रधारेण स पावकेन चक्रेण के विष्णुः इव अर्पितेन तं वानराः प्रेक्ष्य तदा विनेदुः सतानपि प्रेक्ष्य मुदाननाद तेषां कृष्ठरवं निशम्य लङ्कालया भीमतरं विनेदुः ततो महात्मा निपपात तस्मिन् शैलोतमे वानरसैन्यमध्ये हरि उत्तमेभ्यः शिरसा अभिवाद्य विभीषणं तत्र च सस्वजे सह तौ अपि उभौ मानुषराजपुत्रौ तं गन्धमाग्राह्य महौषधीनां बभूवतुः तत्र तदा विशल्याः
उत्तस्तुः अन्ये च हरिप्रवीराः सर्वे विशल्या विरुजाः क्षणेन हरिप्रवीराश्च हताश्च ये स्युः गन्धेन तासां प्रवर ओषधीनां सुप्तानि शान्तेषु इव सम्प्रबुद्धाः यदा प्रभृति लङ्कायां युध्यन्ते हरिराक्षसाः तदा प्रभृति मानार्थम् आज्ञया रावणस्य च ये हन्यन्ते रणे तत्र राक्षसाः कपिकुञ्जरैः हताः तु क्षिप्यन्ते सर्व एव तु सागरे ततो हरिः गन्धवहात्मजस्तु तम् ओषधिशैलम् उदग्रवेगः निनाय वेगात् हिमवन्तमेव पुनश्च रामेण सम् आजगाम इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 4सप्ततितमः सर्गः। सीतारामाभ्यां नमः। 5सप्ततितमः सर्गः। ततो अब्रवीत् महातेजाः सुग्रीवः वानरेश्वरः अर्थ्यं विज्ञापयन् शापि हनुमन्तमिदं वचः यतः हतः कुम्भकर्णः कुमाराश्च निषूदिताः न इदानीम् उपनिर्हारं रावणः दातुमर्हति ये ये महाबलाः सन्ति लघवश्च प्लवङ्गमाः लङ्काम् अभिपतन्तु आशु गृह्य उल्काः प्लवगर्षभाः ततो अस्तङ्गतः स आदित्ये रौद्रे तस्मिन् निशामुखे लङ्काम् अभिमुखाः स उल्काः जग्मुः ते प्लवगर्षभाः उल्काहस्तैः हरिगणैः सर्वतः सम् अभिद्रुताः आरक्षस्ताः विरूपाचाः सहसा विप्रद्रुवुः गोपुर अट्टप्रतोलीषु चर्यासु विविधासु च प्रासादेषु च संहृष्टाः ससृजुः ते हुताशनं तेषां गृहसहस्राणि ददाः हुतभुक्तदा प्रासादाः पर्वत आकाराः पतन्ति धरणीतले अगरुः दह्यते तत्र परं चैव सुचन्दनं मौक्तिकाः मणयः स्निग्धाः वज्रं चापि प्रवाळकं क्षौमं च दह्यते तत्र कौशेयं चापि शोभनम् आविकं विविधं च चौर्णं काञ्चनं भाण्डम् आयुधं नानाविकृतसंस्थानं वाजीभाण्डपरिच्छदं गज ग्रैवेयकक्ष्याश्च रथभाण्डांश्च संस्कृतान् तनुत्राणि च योधानां हस्ति अश्वानां च वर्म च खड्गाधनूंषि जाबाणः बाणाः तोमर अंकुश शक्तयः रोमजं वालजं चर्म व्याघ्रजं च अंडजं बहुः मुक्तामणि विचित्रांश प्रासादांश समन्ततः विविधान् अस्त्रसङ्गातान् अग्निः दगति तत्र वै नानाविधान् गृहान् चित्रान् ददाह हुतभुक्तदा आवासान् राक्षसानां च सर्वेषां गृहगृद्रुणां हेमचित्रतनुत्राणां स्रग्भाण्ड अम्बरधारिणां सीदुपानचल अक्षाणां मदविह्वलगामिनां कान्ता आलम्बितवस्त्राणां शत्रुसञ्जातमन्युनां गदाशूल असिहस्तानां खादतां पिबताम् अपि शयनेषु महार्हेषु प्रसुप्तानां प्रियैः सह त्रस्तानां गच्छतां तूर्णं पुत्रान् आदाय सर्वतः तेषां शतसहस्राणि तथा लङ्कानिवासिनाम् अदहत्पावकः तत्र जज्वाल च पुनः पुनः सारवन्ति महार्हाणि गम्भीरगुणवन्ति च हेमचन्द्र अर्धचन्द्राणि चन्द्रशाला उन्नतानि च तत्र चित्रगवाक्षाणि स अधिष्ठानानि सर्वशः मणिविद्रुमचित्राणि स्पृशन्ति इव दिवाकरं क्रौञ्च बर्हिणवीणानां भूषणानां च निस्वनैः नादितानि अचला आभानि वेश्मानि अग्निः ददाह सह ज्वलनेन परीतानि तोरणानि चकाशिरे विद्युद्भिः इव नद्धानि मेघजालानि गर्मगे ज्वलनेन परीतानि गृहाणि प्रचकाशिरे दावाग्निदीप्तानि यथा शिखराणि महागिरेः विमानेषु प्रक्षुप्ताश्च दह्यमाना वराङ्गनाः त्यक्त आभरणसंयोगाः हाहा इति उच्चैः विचुक्रुषुः तत्र च अग्निपरीतानि निपेतुः भवनानि अपि वज्रहतानि इव शिखराणि महागिरेः तानि निर्दह्यमानानि दूरतः प्रचकाशिरे हिमवत्शिखराणि इव दह्यमानानि सर्वशः हर्म्य अग्रैः दह्यमानैश्च ज्वाला प्रज्वलितैरपि रात्रौ सा दृश्यते लङ्का पुष्पितैः इव किंशुकैः हस्ति
अध्यक्षैः गजैः मुक्तैः मुक्तैश्च तुरगैरपि बभूव लङ्का लोकान्ते भ्रान्तग्राह इव अर्णवः अश्वमुक्तं गजः दृष्ट्वा क्वचित् भीतः अपसर्पति भीताः भीतं गजं दृष्ट्वा क्वचित् अश्वः निवर्तते लङ्कायां दह्यमानायां शुशुभे च महोदधिः छाया संसक्तसलिलः लोहित उद इव अर्णवः सा बभूव मुहूर्तेन हरिभिः दीपिता पुरी लोकस्य अस्य क्षये घोरे प्रदीप्त इव वसुन्धरा नारीजनस्य धूमेन व्याप्तस्य उच्चैः विनेदुषः स्वनः ज्वलनतप्तस्य शुश्रुवे शतयोजनं प्रदग्धकायान् अपरान् राक्षसान् निर्गतान् बहिः सहसा हि उत्पतन्ते स्म हरयः अत युत्सवः उद्गुष्ठं वानराणां च राक्षसानां च निस्वनं दिशो दश समुद्रं च पृथिवीं च व्यनादयत् विशल्यौ च महात्मानौ तौ उभौ रामलक्ष्मणौ असम्भ्रान्तौ जगृहुतुः ते उभे धनुषीवरे ततो विस्फारयामास रामश्च धनुरुत्तमं बभूव तुमुलः शब्दः राक्षसानां भयावहः अशोभत तदा रामः धनुः विस्फारयन् महत् भगवान् इव संक्रुद्धः भवः वेदमयं धनुः उद्गुष्ठं वानराणां च राक्षसानां च निस्वनं जाशब्दः तौ उभौ शब्दौ अति रामस्य शुश्रुवे वानर उद्गुष्ठघोषश्च राक्षसानां च निस्वनः जा शब्दश्चापि रामस्य त्रयं व्याप्य दिशो दश तस्य कार्मुकनिर्मुक्तैः शरैः तत्पुरगोपुरं कैलासशृङ्गप्रतिमं विकीर्णमभवत्भुवि ततो रामशरान् दृष्ट्वा विमानेषु गृहेषु च सन्नाहः राक्षसेन्द्राणां तुमुलः समपद्यत तेषां सन्नह्यमानानां सिंहनादं च कुर्वतां शर्वरी राक्षसेन्द्राणां रौद्रीव समपद्यत आदिष्टाः वानरेन्द्राः ते सुग्रीवेण महात्मना आसन्नं द्वारमासाद्य युध्यध्वं च प्लवङ्गमाः यश्च वः विततं कुर्यात् तत्र तत्रापि उपस्थितः स हन्तव्यः अभिसम्प्लुत्य गज राजशासनदूषकः तेषु वानरमुख्येषु दीप्त उल्का उज्ज्वलपाणिषु स्थितेषु द्वारमाश्रित्य रावणं क्रोध आविशत् तस्य जृम्भितविक्षेपात् व्यामिश्रा वै दिशो दश रूपवानिव रुद्रस्य मन्युः गात्रेषु अदृश्यत स कुम्भं च निकुम्भं च कुम्भकर्ण आत्मजौ उभौ प्रेषयामास संक्रुद्धः राक्षसैर्बहुभिः सह यूपाचः शोणिताक्षश्च प्रजङ्गः कम्पनः तथा निर्ययुः कौम्भकर्णिभ्यां सह रावणशासनात् शशास चैव तान् सर्वान् राक्षसान् स महाबलान् राक्षसा गच्छत अद्यैव सिंहनादं च नादयन् ततस्तु चोदिताः तेन राक्षसाः ज्वलित आयुधाः लङ्कायाः निर्ययुः वीराः प्रणदन्तः पुनः पुनः रक्षसाम्भूषणस्थाभिः बाभिः स्वाभिश्च सर्वशः चक्रुस्ते सप्रभं व्योम हरयश्च अग्निभिः सह तत्र ताराधिपस्य आभा ताराणां भा तथैव च तयोः आभरण आभा च ज्वलिता द्याम अभासयत् चन्द्राभाभूषण आभा च ग्रहाणां ज्वलतां च भाः हरिराक्षससैन्यानि भ्राजयामास सर्वतः तत्र च अर्धप्रदीप्तानां गृहाणां सागरः पुनः भाभिः संसक्तसलिलः छल ऊर्मिः शुशुभे अधिकं पताकाध्वजसंयुक्तम् उत्तम असि परश्वदं भीम अश्वरथमातङ्गं नानापत्तिसमाकुलं दीप्तशूलगदा खड्ग प्रासत्तोमरकार्मुकं तद्राक्षसबलं भीमं घोरविक्रमपौरुषं ददृशे ज्वलितप्रासं किङ्किणीशतनादितं हेमजाल अचितभुजं व्यावेष्टितपरश्वदं व्यागूर्णितमहाशस्त्रं बाणसंसक्तकार्मुकं गन्धमाल्यमधुत्सेक सम्मोदितमहा अनिलं घोरं शूरजन आकीर्णं महा अम्बुदरनिस्वनं तद्दृष्ट्वा बलम् आयातं
राक्षसानां दुरासदं सञ्चचाल प्लवङ्गानां बलम् उच्चैः ननाद च जवेन आप्लुत्य च पुनः तद्बलं रक्षसां महत् अभ्ययात् प्रति अरिबलं पतङ्गा इव पातकं तेषां भुज परामर्श व्यामृष्ट परिग अशनी राक्षसानां बलं श्रेष्ठं भूय परम् अशोभत तत्र उन्मत्ताः इव उत्पेतुः हरयो अथ युयुत्सवः तरुशैलैः अभिघ्नन्तः मुष्टिभिश्च निशाचरान् तथैव आपततां तेषां हरीणां निशितैः शरैः शिरांसि सहसा जह्रुः राक्षसाः भीमविक्रमाः दशनैः हतकर्णाश्च मुष्टिभिः भिन्नमस्तकाः शिलाप्रहारभग्न अङ्गाः विचेरुः तत्र राक्षसाः तथैव अपि अपरे तेषां कपीनाम् असिभिः शितैः प्रवरान् अभितः जग्नुः घोररूपा निशाचराः ग्रन्थम् अन्यं जगान अन्यः पातयन्तम् अपातयत् गर्हमाणं जगर्ह अन्यः दशन्तम् अपरः अदशत् दहति अन्यः ददाति अन्यः ददामि इति अपरः पुनः किं क्लेशयसि तिष्ठ इति तत्र अन्योन्यं बबाशिरे विप्रलम्बितशस्त्रं च विमुक्तकवच आयुधं समुद्यतमहाप्रासं मुष्टिशूल असि कुन्तलं प्रावर्तत महारौद्रं युद्धं वानरराक्षसां वानरान् दशसप्तेति राक्षसाः जग्नुः आहवे राक्षसान् दशसप्तेति वानराश्च अभ्यपातयन् विप्रलम्बितवस्त्रं च विमुक्तकवचध्वजं बलं राक्षसम् आलभ्य वानराः पर्यवारयन् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे पञ्चसप्ततितमः सर्गः सीतारामाभ्यां नमः। षट्सप्ततितमः सर्गः प्रवृत्ते सङ्कुले तस्मिन् घोरे वीरजनक्षये अङ्गदः कम्पनं वीरमास साधारणोत्सुकः आहूय सः अङ्गदं कोपात् ताडयामास वेगितः गदया कम्पनः पूर्वं स चचाल भृश आगतः स संज्ञां प्राप्य तेजस्वी चिक्षेप शिखरं गिरेः अर्दितश्च प्रहारेण कम्पनः पतितो भुवि ततस्तु कम्पनं दृष्ट्वा शोणिताक्षः हतं रणे रथेन अभ्यपतत् क्षिप्रं तत्र अङ्गदमभीतवत् सो अङ्गदं निशितैः बाणैः तदा विव्याधवेगितः शरीरधारणैः तीक्ष्णैः कालाग्निसमविग्रहैः क्षुरक्षुरप्रनाराचैः वत्सदन्तैः शिलीमुखैः कर्निशल्यविपाटैश्च बहुभिः निशितैः शरैः अङ्गदः प्रतिविद्ध अङ्गः वालिपुत्रः प्रतापवान् धनुरुग्रं रथं बाणान् ममर्द तरसा बलि शोणिताच्च ततः क्षिप्रम् असि चर्म सम् आददे उत्पपात तथा क्रुद्धः वेगवान् अविचारयन् तं क्षिप्रतरम् आप्लुत्य परामृश्य अङ्गदः बलिकरेण तस्य तं खड्गं समाचिद्य ननाद च तस्य अंसफलके खड्गं निजगान ततो अङ्गदः यज्ञोपवीतवत् च एनं चिच्छेद कपिकुञ्जरः तं प्रगृह्य महाखड्गं विनद्य च पुनः पुनः वालिपुत्रः अभिदुद्राव रणशीर्षः परान् अरीन् प्रजङ्गसहितः वीरः यूपाक्षस्थो ततो बलि रथेन अभिययौ क्रुद्धः वालिपुत्रं महाबलम् आयसीन्तु गदां गृह्य स वीरः कनकाङ्गदः शोणिताक्षः समाश्वास्य तमेव अनुपपातः प्रजङ्गस्तु महावीरः यूपाक्षसहितः बलि गदया अभिययौ क्रुद्धः वालिपुत्रं महाबलं तयोः मध्ये कपिश्रेष्ठः शोणिताक्ष प्रजङ्गयोः विशाखयोः मध्यगतः पूर्णचन्द्र इव आबभौ अङ्गदं परिरक्षन्तौ मैन्दः द्विविध एव च तस्य तस्ततुः अभ्यासे परस्पर दिदृक्षया अभिपेतुः महाकायाः प्रतियत्ताः महाबलाः राक्षसाः वानरान् रोषात् असि बाणगदाधराः त्रयाणां वानरेन्द्राणां त्रिभिः राक्षसपुङ्गवैः संसक्तानां महद्युद्धम् अभवत् रोमहर्षणं ते तु वृक्षान् समादाय सम्प्रचिक्षिपुः आहवे खड्गेन प्रतिचिक्षेप तान् प्रजङ्गः महाबलः रथान् अश्वान् द्रुमान् शैलान् प्रतिचिक्षिपुः आहवे शरओगैः प्रतिचिच्छेद तान् यूपाक्षः महाबलः सृष्टान् विविधमैन्धाभ्यां द्रुमान् उत्पाट्य वीर्यवान् भवञ्च गदया मध्ये शोणिताक्षः प्रतापवान् उद्यम्य विपुलं खड्गं परमर्मविदारणं
प्रजङ्गः वालिपुत्राय अभिदुद्राववेगितः तम् अभ्यासगतं दृष्ट्वा वानरेन्द्रः महाबलः आजगान अश्वकर्णेन द्रुमेण अतिबलः तदा बाहुं च अस्य स निस्त्रिंशम् आजगान स मुष्टिना वालिपुत्रस्य घातेन स पपात क्षितौ असिः तं दृष्ट्वा पतितं भूमौ खड्गं मुसलसन्निभं मुष्टिं संवर्तयामास वज्रकल्पं महाबलः स ललाटे महावीर्यम् अङ्गदं वानरर्षभम् आजगान महातेजाः स मुहूर्तं चचालः स संज्ञां प्राप्य तेजस्वी वालिपुत्रः प्रतापवान् प्रजङ्गस्य शिरकायात् पातयामास मुष्टिना स यूपाचः अश्रुपूर्णाक्षः पितृव्ये निगतेरणे अवरुह्य रथाक्षिप्रं क्षीण इषु खड्गमाददे तम् आपतन्तं सम्प्रेक्ष्य यूपाक्षं द्विविधः त्वरन् आजगान उरसी क्रुद्धः जग्राह च बलाद्बली गृहीतं भ्रातरं दृष्ट्वा शोणिताक्षः महाबलः आजगान महातेजा वक्षसि द्विविधं ततः स ततो अभिहतः तेन चचाल च महाबलः उद्यतां च पुनस्तस्य जहार द्विविधः गदाम् एतस्मिन्नन्तरे मैन्दः द्विविध अभ्यासम् आगमत यूपाक्षं ताडयामास तलेन उरसी वीर्यवान् तौ शोणिताक्ष यूपाक्षौ प्लवङ्गाभ्यां तरस्विनौ चक्रतुः समरे तीव्रम् आकर्ष उत्पाटनं भृशं द्विविधः शोणिताक्षं तु द्विदधार नखैर्मुखे निष्पिपेश स वीर्येण चितौ आविद्य वीर्यवान् यूपाक्षम् अभिसंक्रुद्धः मैन्दः वानरपुङ्गवः पीडयामास बाहुभ्यां पपात स हतश्चितौ हत प्रवीराः व्यतीताः राक्षसेन्द्रचमूः तथा जगाम अभिमुखी सा तो कुम्भकर्ण आत्मजः यतः आपतन्तीं स वेगेन कुम्भः तां सान्त्वयञ्चमूम् अत उत्कृष्टमहावीर्यैः लब्धलक्षैः प्लवङ्गमैः निपातितमहावीरां दृष्ट्वा रक्षचमूं तदा कुम्भः प्रचक्रे तेजस्वी रणे कर्मसु दुष्करं स धनुर्धन्विनां श्रेष्ठः प्रगृह्य सुसमाहितः मुमोच आशीविषप्रख्यान् शरान् देहविदारणान् तस्य तत्शुशुभे भूयः स शरं धनुरुत्तमं विद्युत् ऐरावत अर्चिष्मत् द्वितीय इन्द्रधनुः यथा आकर्णकृष्टमुक्तेन जगान द्विविधं तदा तेन हाटकप्रमुपुङ्केन पत्रिणा पत्रवाससा सहसा अभिहतस्तेन विप्रमुक्तपदः स्वरन् निपपात त्रिकूट आभः विह्वलन् प्लवगोत्तमः मैन्दस्तु भ्रातरं तत्र भग्नं दृष्ट्वा महाहवे अभिदुद्राववेगेन प्रगृह्य विपुलां शिलां तां शिलां तो प्रचिक्षेप राक्षसस्य महाबलः बिभेदतां शिलां कुम्भः प्रसन्नैः पञ्चभिः शरैः सन्धाय च अन्यं सुमुखं शरम् आशीविशोपमम् आजगान महातेजा वक्षसि द्विविध अग्रजं सतु तेन प्रकारेण मैन्दः वानरयूतपः मर्मणि अभिहतः तेन पपात भुविमूर्छितः अङ्गदः मातुलौ दृष्ट्वा मतितौ तु महाबलौ अभिदुद्राववेगेन कुम्भम् उद्यतकार्मुकं तम् आपतन्तं विव्याध कुम्भः पञ्चभिरायसैः त्रिभिः च अन्यैः शितैर्बाणैः मातङ्गम् इव तोमरैः सह अङ्गदं बहुभिः बाणैः कुम्भः विव्याध वीर्यवान् अकुण्डधारैः निशितैः तीक्ष्णैः कनकभूषणैः अङ्गदः प्रतिविद्ध अङ्गः वालिपुत्रः न कम्पते शिलापादपवर्षाणि तस्य मूर्ध्नेव वर्षः स प्रचिच्छेद तान् सर्वान् बिभेद स पुनः शिलाः कुम्भकर्णात्मजः श्रीमान् वालिपुत्रसमीरितान् आपतन्तं स सम्प्रेक्ष्य कुम्भः वानरयूतपं भुवौ विव्याध बाणाभ्याम् उल्काभ्याम् इव कुञ्जरं तस्य शुश्रावरुधिरं पिहिते च अस्य लोचने अङ्गदः पाणिना नेत्रे पिधाय रुधिर उच्छिते सालम् आसन्नम् एकेन परिजग्राह पाणिना सम्पीड्य उरसि सस्कन्दं करेण अभिनिवेश्य च किञ्चित् अभ्यवनम्य येनम् उन्ममात महारणे तस्मिन् तम् इन्द्रकेतु प्रतिमं वक्षं मन्दरसन्निभं सम् उत्सृजत वेगेन मिषतां सर्वरक्षसां स चिच्छेद शितैर्बाणैः सप्तभिः कायभेदनैः अङ्गदः विव्यते अभीष्णं स पपात मुमोह च अङ्गदं पतितं दृष्ट्वा सीदन्तम् इव सागरे दुरासदं हरिश्रेष्ठाः राघवाय निवेदयन् रामः तु व्यतीतं श्रुत्वा वालिपुत्रमहाहवे व्याधिदेश हरिश्रेष्ठान्
जाम्बवत् प्रमुखांस्ततः ते तु वानरश्वर्दूलाः श्रुत्वा रामस्य शासनम् अभिपेतुः संक्रुद्धाः कुम्भम् उद्यतकार्मुकं ततो द्रुमशिलाहस्ताः कोपसंरक्तलोचनाः रीरक्षिष्यन्तः अभ्यपतन् अङ्गदं वानरशभाः जाम्बवांश्च शुशेनश्च वेगदर्शी च वानरः कुम्भकर्ण आत्मजम्बीरं क्रुद्धाः सम् अभिदुद्रुवुः समीक्ष्य आपततः तांस्तु वानरेन्द्रान् महाबलान् आववार शरओगेन नगेन इव जलाशयं तस्य बाणपथं प्राप्य न शेकुः अपि वीक्षितुम् वानरेन्द्राः महात्मानः वेलामिव महोदधिः तांस्तु दृष्ट्वा हरिगणान् शरवृष्टिभिः अर्दितान् अङ्गदं पृष्ठतः कृत्वा भ्रातृजं प्लवगेश्वरः अभिदुद्राव सुग्रीवः कुम्भकर्ण आत्मजं रणे शैलसानुशरं जनागं वेगवान् इव केसरी उत्पाट्य स महावृक्षान् अश्वकर्णादिकान् बहून् अन्यांश विविधान् वृक्षान् शिक्षेप स महाकपिः तां चादयन्तीम् आकाशं वृष्टिं दुरासदां कुम्भकर्ण आत्मजः श्रीमान् चिच्छेद स्वशरैः शितैः अभिलक्ष्येण तीव्रेण कुम्भेन निशितैः शरैः आचिताः ते द्रुमाः रेजुः यथा घोरा शतघ्नयः द्रुमवर्षं तो तद्भिन्नं दृष्ट्वा कुम्भेन वीर्यवान् वानराधिपतिः श्रीमान् महासत्त्वः न विद्यते स विद्यमानः सहसा सहमानः तु तांशरान् कुम्भस्य धनुराक्षिप्य बभञ्ज इन्द्रधनुप्रभम् अवप्लुत्य ततः शीघ्रं कृत्वा कर्मसु दुष्करम् अब्रवीत् कुपितः कुम्भं भग्नशृङ्गम् इव द्वीपं निकुम्भ अग्रज वीर्यं ते बाणवेगं तद् अद्भुतं सन्नतिश्च प्रभावश्च तव व रावणस्य वा प्रह्लाद बलि वृत्रघ्न कुबेर वरुणोपमा एकस्त्वम् अनुजातो असि पितरं बलवत्तरं त्वाम् एव एकं महाबाहुं शूलहस्तम् अरिन्दमं त्रिदशा न अतिवर्तन्ते जितेन्द्रियम् इव आदयः विक्रमस्व महाबुद्धे कर्माणि मम पश्य च वरदानात् पितृभ्यः ते सहते देवदानवान् कुम्भकर्णः तु वीर्येण सहते च सुरासुरान् धनुषी इन्द्रजितस्तुल्यः प्रतापे रावणस्य च त्वम् अद्य रक्षसां लोके श्रेष्ठो असि बलवीर्यतः महाविवर्धं समरे मया सह तव अद्भुतम् अद्य भूतानि पश्यन्तु शक्रशम्बरयोः इव कृतम् अप्रतिमं कर्म दर्शितं च अस्त्रकौशलं पतिता हरिवीराश्च त्वया एते भीमविक्रमाः उपालम्ब भयाच्चैव न असि वीरमया हतः कृतकर्म परिश्रान्तः विश्रान्तः पश्य मे बलं तेन सुग्रीववाक्येन स अवमानेन मानितः अग्नेः आज्यहुतस्य इव तेजः तस्य अभ्यवर्धत ततः कुम्भस्तु सुग्रीवं बाहुभ्यां जगृहे तथा गजौ इव अतीतमधौ निश्वसन्तौ मुहुर्मुहुः अन्योन्यगात्रग्रथितौ घर्षन्तौ इतरेतरं स धूमा मुखतः ज्वालां विसृज्यन्तौ परिश्रमात् तयोः पाद अभिगादात् च निमग्ना च अभवत्मही व्याघूर्णिततरङ्गश्च चुक्षुभे वरुणालयः ततः कुम्भं समुत्क्षिप्य सुग्रीवः लवणाम्बसि पातयामास वेगेन दर्शयन् उददेहे तलं ततः कुम्भनिपातेन जलराशिः समुत्थितः विन्ध्यमन्दरसङ्काशः विषसर्पसमन्ततः ततः कुम्भसमुत्पत्य सुग्रीवम् अभिपात्य च आजगान उरसि क्रुद्धः वज्रकल्पेन मुष्टिना तस्य वर्म च पुस्फोट संजज्ञे चापि शोणितं तस्य मुष्टिमहावेगः प्रतिजग्ने अस्थिमण्डले तस्य वेगेन तत्र आसीत् तेजः प्रज्वलितं महत् वज्रनिष्पेष सञ्जाता ज्वाला मेरोः यथा गिरेः स तत्र अभिहतः तेन सुग्रीवः वानरर्षभः मुष्टिं संवर्तयामास वज्रकल्पं महाबलः अर्चिः सहस्रविकच रविमण्डलवर्चसं स मुष्टिं पातयामास कुम्भस्य उरसि वीर्यमान् स तु तेन प्रहारेण विह्वलः वृषपीडितः निपपात तथा कुम्भः गत अर्चिर् इव पावकः मुष्टिना अभिहतः तेन निपपात आशु राक्षसः लोहिताङ्गः इव आकाशात् दीप्तरश्मिः यदृच्छया कुम्भस्य पततः रूपं भग्नस्य उरसि मुष्टिना बभौ रुद्र अभिपन्नस्य
यथा रूपं गवां पतेः तस्मिन् हते भीमपराक्रमेण प्लवङ्गमानां वृषभेन युद्धे महीपुषशैला स वना चचाल भयं च रक्षांसि अधिकं विवेश इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ययुद्धकाण्डे षट्सप्ततितमः सर्गः। सीतारामाभ्यां नमः। सप्तसप्ततितमः सर्गः। निकुम्भः भ्रातरं दृष्ट्वा सुग्रीवेण निपातितं प्रदहन्निव कोपेन वानरेन्द्रमुपै उदैक्षत ततस्रग्धाम सन्नद्धं दत्त पञ्च अङ्गुलं शुभम् आददे परिगम्भीरः महेन्द्रशिखरोपमं हेमपट्टपरिक्षिप्तं वज्रविद्रुमभूषितं यमदण्डोपमं भीमं रक्षसां भयनाशनं तम् आविद्य महातेजाः शक्रध्वज सम ओजसं निनाद विवृत्त आस्यः निकुम्भः भीमविक्रमः उरोगतेन निष्केण भुजस्थैः अङ्गदैः अपि कुण्डलाभ्यां च चित्राभ्यां मालया च स चित्रया निकुम्भः भूषणैः भाति तेन स्म परिगेण च यथा इन्द्रधनुषा मेघः स विद्युत् स्तनयितृमान् परिग अग्रेण स्फुस्फोट वातग्रन्थिः महात्मनः प्रज्ज्वाल स घोषश्च विधूम इव पावकः नगर्या विटपावत्याः गन्धर्वभवन उत्तमैः स तारागणनक्षत्रं स चन्द्रसं स महाग्रहं निकुम्भपरिगापूर्णं भ्रमति इव नभस्थलं दुरासदश्च संजज्ञे परिग आभरणप्रभः क्रोध इन्धनः निकुम्भाग्निः युगान्त अग्निरिव उत्थितः राक्षसावान् राश्चापि न शेकुः सन्दितुं भयात् हनुमांस्तु विवृत्य उरः तस्थौ प्रमुखतः बलि परिगोपम बाहुस्तु परिगं भास्करप्रभं बलि बलवतः तस्य पातयामास वक्षसि स्थिरे तस्य उरसि व्यूढे परिगः शतताकृतः विकीर्यमाणः सहसा उल्का शतम् इव अम्बरे सतुतेन प्रहारेण न चचाल महाकपिः परिगेण समादूतः यदा भूमिच्छले अचलः स तथा अभिगतः तेन हनुमान् प्लवगोत्तमः मुष्टिं संवर्तयामास बलेन अतिमहाबलः तम् उद्यम्य महातेजा निकुम्भ उरसि वीर्यवान् अभिचिच्चेव वेगेन वेगवान् वायुविक्रमः तत्र पुष्पोडबर्मा अस्य प्रसुस्राव च शोणितं मुष्टिना तेन संजज्ञे मेघे विद्युत् इव उत्थिता सतुतेन प्रहारेण निकुम्भः विचचाल च स्वस्थश्चापि निजग्राह हनुमन्तं महाबलं चुक्रुषुश्च तदा संख्ये भीमं लङ्कानिवासिनः निकुम्भेन उद्यतं दृष्ट्वा हनुमन्तं महाबलं स तथा ह्रियमाणो अपि हनुमान् तेन रक्षसा आजगान अनिलसुतः वज्रकल्पेन मुष्टिना आत्मानं मोक्षयित्वा अथ चितौ अभ्यवपत्यत हनुमान् उन्ममाथ आशु निकुम्भं मारुतात्मजः निक्षिप्य परम आयत्तः निकुम्भं निष्पिपेश च उत्पत्य च अस्य वेगेन पपात उरसि वेगवान् परिगृह्य च बाहुभ्यां परिवृत्य शिरोधराम् उत्पाटयामास शिरः भैरवं नदतो महत् अथ निनदति सादितैर्निकुम्भे पवनसुतेन रणे बभूव युद्धं दशरथसुतः राक्षसेन्द्रसून्वः वृषातरम् आगतरोषयोः सुभीमं व्यपेते तु जीवे निकुम्भस्य हृष्टा विनेदुः प्लवङ्गाः दिशः सस्वनुश्च चचाल इव च उर्वी पपात इव स द्यौः बलं राक्षसानां भयं च आविवेश इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे सप्ततितमः सर्गः। सीतारामाभ्यां नमः। अष्टसप्ततितमः सर्गः। निकुम्भं निहतं श्रुत्वा कुम्भं च विनिपातितं रावणः परम अमर्षि प्रज्ज्वाल अनलः यथा नैऋतः क्रोधशोकाभ्यां द्वाभ्यां तु परिमूर्छितः खरपुत्रं विशालाक्षं मकराक्षम् अचोदयत् गच्छ पुत्र मया आज्ञप्तः बलेन अभिसमन्वितः विरागमं लक्ष्मणं चैव जहीतौ स वनौकसौ रावणस्य वचः श्रुत्वा शूरमाणिकरात्मजः बाडमिति अब्रवीत् हृष्टः मकराक्षः निशाचरं सो अभिवाद्य दशग्रीवं कृत्वा चापि प्रदक्षिणं निर्जगाम
गृहात् शुभ्रात् रावणस्य आज्ञया बलि समीपस्थं बल अध्यक्षं करपुत्रः अब्रवीत् वचः रथम् आनीयतां तूर्णं सैन्यं तु आनीयतां त्वरात् तस्य तद्वचनं श्रुत्वा बल अध्यक्षः निशाचरः स्यन्दनं च बलं चैव समीपं प्रत्यपादयत् प्रदक्षिणं रथं कृत्वा समारुह्य निशाचरः सूतं सञ्चोदयामास शीघ्रं वै रथमावह अथ तान् राक्षसान् सर्वान् मकराक्षः अब्रवीत् इदं यूयं सर्वे प्रयुध्यध्वं पुरस्तात् मम राक्षसाः अहं राक्षसराजेन रावणेन महात्मना आज्ञप्तः समरे हन्तुं तौ उभौ रामलक्ष्मणौ अद्य रामं वदिष्यामि लक्ष्मणं च निशाचराः शाकामृगं च सुग्रीवं वानरांश शरोत्तमैः अद्य शूलनिपातैश्च वानराणां महाचमूं प्रदहिष्यामि सम्प्राप्तं शुष्क इन्धनमिव अनलः मकराक्षस्य तच्छ्रुत्वा वचनं ते निशाचराः सर्वे नाना आयुध उपेताः बलवन्तः समाहिताः ते कामरूपिणः क्रूराः दंशिनः पिङ्गल ईक्षणाः मातङ्गा इव नर्दन्तः ध्वस्तकेशा भयावहाः परिवार्य महाकायाः महाकायं करात्मजम् अभिजग्मुः ततो हृष्टाः चालयन्तः वसुन्धरां शङ्खबेरी सहस्राणां आहतानां समन्ततः श्वेलित आस्फोटितानां च तत्र शब्दः महानभूत प्रभृष्टः अथ करात् तस्य प्रथोदः सारथेः तदा पपात सहसा दैवात् ध्वजः तस्य तु रक्षसः तस्य ते रथसंयुक्ताः हया विक्रम वर्जिताः चरणैः आकुलैः गत्वा दीनाः स अस्त्रमुखाः ययुः प्रवाति पवनः तस्मिन् सम्पांसुः करदारुणः निर्याणे तस्य रौद्रस्य मकराक्षस्य दुर्मतेः तानि दृष्ट्वा निमित्तानि राक्षसाः वीर्यवत्तमाः चिन्तनिर्गताः सर्वे यत्र तौ रामलक्ष्मणौ गणगजमहिष अङ्गतुल्यवर्णाः समरमुखेषु असकृत् गदा असि भिन्नाः अहमहमिति युद्धकौशलाः ते रजनिचराः परिभ्रमुः मुहुः ते इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 870तमः सर्गः सीतारामाभ्यां नमः 1:80तमः सर्गः निर्गतं मकराक्षं ते दृष्ट्वा वानरपुङ्गवाः प्लुत्य सहसा सर्वे योद्धुकामाः व्यवस्थिताः ततः प्रवृत्तं सुमहत् तद्युद्धं लोमहर्षणं निशाचरैः प्लवङ्गानां देवानां दानवैरिव वृक्षशूलनिपातैश्च गदा परिगपातनैः अन्योन्यं मर्दयन्ति स्म तदा कपिनिशाचराः शक्तिखड्गगदाकुन्तैः तोमरैश्च निशाचराः पट्टिशैर्बिन्दिपालैश्च बाणपातैः समन्ततः पाशमुद्गरदण्डैश्च निर्गातैश्च अपरैः तथा कदरं कपिसिंहानां चक्रुः ते रजनीचराः बाणवोगैः अर्दिताश्चापि करपुत्रेण वानराः सम्भ्रान्तमनसः सर्वे दुद्रुवुः भयपीडिताः तान् दृष्ट्वा राक्षसाः सर्वे द्रवमाणान् मनोकसः नेदुः ते सिंहवदृप्ताः राक्षसाः जितकाशिनः विद्रवत्सु तदा तेषु वानरेषु समन्ततः रामः तान् वारयामास शरवर्षेण राक्षसान् वारितान् राक्षसान् दृष्ट्वा मकराक्षः निशाचरः कोप अनलसमाविष्टः वचनं च इदमब्रवीत् तिष्ठ राम मया सार्धं द्वन्द्वयुद्धं भविष्यति त्याजयिष्यामि ते प्राणान् धनुर्मुक्तैः शितैः शरैः तदा दण्डकारण्ये पितरं हतवान् मम तद् अग्रतः स्वकर्मस्थं स्मृत्वा रोषो अभिवर्धते दह्यन्ते वृषम् अङ्गानि दुरात्मन् मम राघव यन्मया असि न दृष्टः त्वं तस्मिन् काले महावने दिष्ट्या असि सदर्शनं राम मम त्वं प्राप्तवानिह काङ्क्षितः असि क्षुधार्थस्य सिंहस्य इव इतरः मृगः अद्य मद्बाणवेगेन प्रेतः अङ्गविषयं गतः प्रेतराट्विषयं गतः ये त्वया निहताः शूराः सह तैश्च वसिष्यसि बहूनत्र किमुक्तेन शृणु रामवचो मम पश्यन्तु सकला लोकाः त्वां मां चैव धनाजिरे अस्त्रैः वा गदया वापि बाहुभ्यां वारणाजिरे अभ्यस्तं येन वा राम वर्ततां तेन वा मृदं मकराक्षवचः श्रुत्वा रामः दशरथात्मजः अब्रवीत् मप्रहसन् वाक्यम् उत्तरोत्तरवादिनं कत्तसे किं मृता रक्षः बहूनि असदृशानि ते न रणे शक्यते जेतुं विना युद्धेन वाग्बला 14 सहस्राणि रक्षसां त्वत्पिता च यः त्रिशिरादूषणश्चापि दण्डके निगतो मया
आशिताश्चापि मांसेन गृध्र गोमायुवायसा भविष्यन्ति अद्य वैपाप तीक्ष्ण तुण्ड नख अङ्कुशाः राघवेण एव मुक्तस्तु मकराक्षकमहाबलः बाणवोगान् अमुचत् तस्मै राघवाय रणाजिरे तांशरांशरवर्षेण रामश्चिच्छेदनेन एकदा निपेदुः भुवि विच्छिन्नाः रुक्मपुङ्काः सहस्रशः तद्युद्धम् अभवत् तत्र समेत्य अन्योन्यमोजसा करराक्षसपुत्रस्य सूनोः दशरथस्य च जीमूतयोः इव आकाशे शब्दः ज्यातलयोरिव धनुर्मुक्तः स्वन अन्योन्यं श्रूयते च रणाजिरे देवदानवगन्धर्वाः किन्नराशमः उरगाः अन्तरिक्षगताः सर्वे द्रष्टुकामाः तदद्भुतं विद्धमन्योन्यगात्रेषु द्विगुणं वर्धते बलं कृतपरिकृत अन्योन्यं प्रतिकृत अन्योन्यं कुरुतां तौ रणाजिरे राममुक्तांस्तु बाणौगान् राक्षसः तु अच्छिनत्रणे रक्षमुक्तांस्तु रामः वै न एकदा प्राचीनशरैः बाणवोगवितताः सर्वाः दिशश्च प्रदिशस्तथा सञ्छन्नवसुधा चैव समन्तात् न प्रकाशते ततः क्रुद्धः महाबाहुः धनुश्चिच्छेदसंयुगे अष्टाभिः अथ नाराचैः सूतं विव्याधराघवः विद्वा रथं शरैरामः हत्वा अश्वान् अपातयत् वीरतः वसुधास्तः स मकराक्षः निशाचरः तत्तिष्ठत् वसुधां रक्षकः शूलं जग्राहपाणिना त्रासनं सर्वभूतानां युगान्त अग्निसमप्रभं दुरवापं महक्षोलं रुद्रः दत्तं भयङ्करं जज्ज्वाल्यमानम् आकाशे संहार अस्त्रम् इव अपरं यं दृष्ट्वा देवताः सर्वाः भयार्ता विधृता दिशः विभ्राम्य च महर्षोलं प्रज्वलन्तं निशाचरः सक्रोधात् प्राहिणोत् तस्मै राघवाय महाहवे तम् आपतन्तं ज्वलितं करपुत्र कराच्युतं बाणश्चतुर्भिः आकाशे शूलं चिच्छेदराघवः स भिन्नः न एकदा शूलः दिव्यहाटक मण्डितः व्यशीर्यत महा इव रामबाण अर्दितः भुवि तत्शूलं निकतं दृष्ट्वा रामेण अक्लिष्टकर्मणा साधु साधु इति भूतानि व्याहरन्ति नभोगताः तं दृष्ट्वा निकतं शूलं मकराक्षः निशाचरः मुष्टिमुद्यम्य काकुस्तं तिष्ठ तिष्ठ इति च अब्रवीत् सतं दृष्ट्वा पतन्तं तो प्रकस्य रघुनन्दनः पावक अस्त्रं ततो रामः सन्ददेतु शरासने तेन अस्त्रेण हतं रक्षकः काकुस्तेन तदारणे सञ्चिन्न हृदयं तत्र पपात च ममार च दृष्ट्वा च राक्षसाः सर्वे मकराक्षस्य पातनं लङ्कामेव प्रधावन्त रामबाणभय अर्दिताः दशरथनृपसूनुबाणवेगैः रजनिचरं निकतं करात्मजं तं प्राददृशुगोत देवताः प्रकृष्टाः गिरिमिव वज्रहतं यदा विकीर्णम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ययुद्धकाण्डे 19 सर्गः सीतारामाभ्यां नमः। 80 सर्गः मकराक्षं हतं श्रुत्वा रावणः समितिञ्जयः रोषेण महताविष्टः दन्तान् कटकटाय च कुपितश्च तदा तत्र किं कार्यम् इति चिन्तयन् आदिदेश अथ संक्रुद्धः रणाय इन्द्रजितं सुतं जहि वीरमहावीर्यो भ्रातरो रामलक्ष्मणौ अदृश्यो दृश्यमानो वा सर्वथा त्वं बल अधिकः त्वम् अप्रतिमकर्माणम् इन्द्रं जयसि संयुगे किं पुनः मानुषौ दृष्ट्वा न वदिष्यसि संयुगे तथा उक्तः राक्षसेन्द्रेण प्रतिगृह्य पितुर्वचः यज्ञभूमौ स विधिवत् पावकं जुह्वा इन्द्रजित् जुह्वतुश्चापि तत्र अग्निं रक्त उष्णीषधराः स्त्रियः आजग्मुः तत्र सम्भ्रान्ताः राक्षसः यत्र रावणिः शस्त्राणि शरपत्राणि समिदः अथ बिभीतिकाः लोहितानि च वासांसि स्रुवं कर्णायसं तथा सर्वतः अग्निं समास्तीर्य शरपत्रैः स तोमरैः छागस्य सर्वकृष्णस्य गलं जग्राह जीवतः सकृत् होम समिद्धस्य विधूमस्य महा अर्चिषः बभूवुः तानि लिङ्गानि विजयं दर्शयन्ति च प्रदक्षिण आवर्तशिखः तप्तहाटकसन्निभः हविः तत् प्रतिजग्राह पावकः स्वयम् उत्थितः हुत्वा अग्निं तर्पयित्वा अथ देवदानवराक्षसान् आरुरोह रथश्रेष्ठम् अन्तर्दानगतं शुभं स वाजिभिः चतुर्भिस्तु बाणैस्तु निशितैः युतः आरोपितमहाचापः शिशुभे स्यन्दनोत्तमः जाज्वल्यमानः वपुषा तपनीय परिच्छदः मृगैश्च
मृगैः चन्द्र अर्धचन्द्रैः च स रथः सम् अलङ्कृतः जाम्बूनदमहाकम्बुः दीप्तपावकसन्निभः बभूव इन्द्रजितः केतुः वैडूर्यसमलङ्कृतः तेन च आदित्यकल्पेन ब्रह्मास्त्रेण च पालितः स बभूव दुरादर्शः रावणिः सुमहाबलः स अभिनिर्याय नगरात् इन्द्रजित् समितिञ्जयः हुत्वा अग्निं राक्षसैः मन्त्रैः अन्तर्धानगतः अब्रवीत् अद्य हत्वा रणे योतौ मिथ्या प्रव्रजितौ वनौ जयं पित्रे प्रदास्यामि रावणाय रणे अधिकम् अद्य निर्वाणराम् ऊर्वीं हत्वा रामं च लक्ष्मणं करिष्ये परमां प्रीतिम् इत्युक्त्वा अन्तर्दीयत आपपात संक्रुद्धः दशग्रीवेण चोदितः तीक्ष्णकार्मुकनाराजैः तीक्ष्णास्तु इन्द्ररिपु रणे स ददश महावीर्यौ नागौ त्रिशिरसौ इव सृजन्तौ इषुजालानि वीरौ वानरमध्यगौ इमौ तौ इति संचिन्त्य सज्जं कृत्वा च कार्मुकं सन्ततान इषुधाराभिः पर्जन्य इव वृष्टिमान् स तु वैहायस रथः युधितौ रामलक्ष्मणौ आचक्षुः विषये तिष्ठन् विव्याध निशितैशरैः तौ तस्य शरवेगेन परितौ रामलक्ष्मणौ धनुषि स शरे कृत्वा दिव्यम् अस्त्रं प्रचक्रतुः प्रच्छादयन्तौ गमनं शरजालैः महाबलौ तम् अस्त्रैः सूर्यसङ्काशैः नैव स्पर्शतुः शरैः स हि धूम अन्धकारं च चक्रे प्रच्छादयन् नभः जिषश्च अन्तर्ददे श्रीमान् निहार तमसावृताः नैव जातलनिर्घोषः न च नेमि कुरस्वनः शुश्रुवे चरतः तस्य न च रूपं प्रकाशते घन अंधकारे तिमिरे शिलावर्षम् इव अद्भुतं स ववर्ष महाबाहुः नारा च शरवृष्टिभिः स रामं सूर्यसङ्काशैः शरैः दत्तवरैः भृशं विव्याधसमरे क्रुद्धः सर्वगात्रेषु रावणिः तौ हन्यमानौ नाराचैः दाराभिरिव पर्वतौ हेमपुङ्कान् नरव्याघ्रो तिग्मान् मुमुचतुः शरान् अन्तरिक्षे समासाद्य रावणिं क्वङ्गपत्रिणः विकृत्य पदगाभूमौ पेतुः ते शोणित आप्लुताः अतिमात्रं शर ओगेन दीप्यमानौ नरोत्तमं तान् इषून् पततः बल्लैः अनैकैः विचकर्ततुः यतो हि ददृशाः ते तौ शरान् निपतितान् शितान् ततस्तु तौ दाशरथी ससृजाते अस्त्रम् उत्तमं रावणिः तु दिशः सर्वा रथेन अतिरथः अपतत् विव्याध तौ दाशरथी लघु अस्त्रः निशितैः शरैः तेन अतिविद्धौ तौ वीरौ रुक्मपुङ्कैः सुसंहतैः बभूवतुः दाशरथी पुष्पितौ इव किंशुकौ न अस्य वेगगतिं कश्चित् न च रूपं धनुष्यरान् न च अस्य विदितं किञ्चित् सूर्यस्य इव अभ्रसंप्लवे तेन विद्धाश्च हरयः निगताश्च गत असवः बभूवुः शतशः तत्र पतिता धरणीतले लक्ष्मणः तु ततक्रुद्धः भ्रातरं वाक्यमब्रवीत् ब्राह्मम् अस्त्रं प्रयोक्ष्यामि वदार्थं सर्वरक्षसां तमुवाच ततो रामः लक्ष्मणं शुभलक्षणं न एकस्य हेतोः रक्षांसि पृथिव्यां हन्तुमर्हसि अयुध्यमानं प्रच्छन्नं प्राञ्जलिं शरणागतं पलायमानं मत्तं वा न हन्तुं त्वाम् इह अर्हसि तस्य एव तु वदे यत्नं करिष्यामि महाभुज आदेक्ष्यावः महावेगान् अस्त्रान् आशीविशोपमान् तं येन मायिनं क्षुद्रम् अन्तर्हितरथं बलात् राक्षसं निघनिष्यन्ति दृष्ट्वा वानरयूतपाः यदि एष भूमिं विशते दिवं वा रसातलं वापि नभस्थलं वा एवं दिगूढो अपि मम अस्त्रदग्धः पतिष्यते भूमितले गत असुः इत्येवमुक्त्वा वचनं महार्तं रघुप्रवीरः प्लवगर्षभैः वृतः वदाय रौद्रस्य नृशंसकर्मणः तदा महात्मा त्वरितं निरीक्षते इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये 80तमः सर्गः सीतारामाभ्यां नमः।